योगासनाय नमः, पद्मासनाय नमः, विमलासनाय नमः, कुटिलाशक्तये नमः, महागणपति भीमरुद्रासनाय नमः, महागणपति भीमरुद्रमूर्तये नमः। ॐ ईशानमूर्धाय नमः, तत्पुरुषवक्त्राय नमः, अघोर। ॐ हों ईशानमूर्धाय नमः मूर्धनि, ॐ ह्रीं तत्पुरुषवक्त्राय नमः वक्त्रे, ॐ हुं अघोरहृदयाय नमः हृदये, ॐ ह्रीं वामदेवगुह्याय नमः नाभौ, ॐ हुं सत्योजातमूर्तये नमः पादयोः, ॐ हुं शान्तितीर्थगणाय नमः मूर्धनि, ॐ ह्रीं शान्तिगणाय नमः वक्त्रे, ॐ हुं विद्यागणाय नमः हृदये, ॐ ह्रीं प्रतिष्ठागणाय नमः नाभौ, ॐ लं निवृत्तिगणाय नमः पादयोः। मन्द्रपदवर्णभुवनतत्त्वकल्पिताय செல்வமகாகணபதி ஸ்ரீமருத்ராய நமः சர்வாண்யோ। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपवसर्वस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदितस्येमनाः। செல்வமகாகணபதி ஸ்ரீமருத்ராய நமः வித்யாதேனாய நமः மூலமந்திரபூர்வகம் தீமருத்ராய நமः மூலேன ஆவாஹ்ய ஆவாஹன ஸ்தாபன சன்னிதான சன்னிரோதன திக்பந்தன அவகுண்டன தாளத்ரீ நிர்வாதி பாசாங்குச முத்ராः பிரதர்శ நிரோதார்க்யம் தத்வா மகாகணபதி பீமருத்ராய நமः கும்பேஷு ஸ்தூலம் சாநித்யம் குரு குரு இது விஜ்ஞாபியாம்। ரொம்ப போர்ஸ் அடிச்சிருக்காங்க, காலி பண்ணிட்டாங்க 5 நிமிஷம். ஆத்மதத்த வித்யாதத்த மகாவிஷ்ணு மகாகணபதி பீமருத்ராய நமः பிண்டாதிபதி புஷ்பதாமாதிதலங்கத்ய அஸ்ரேன கண்டாம்பாதேன மனோகமுத்ராம் திருஷீத தஸ்வாமி பீடசக்தி ஸ்தானே வல்லபாம்பிகாய நமः சம்பூஜ்யார்க்யம் தத்தா லயாங்கரேவதாभ्यो नमः। ஓம் ஓம் ஈசானமூர்த்தாய நமः, ஓம் கீம் தத்புருஷவக்த்ராய நமः, ஓம் ஹோரஹృదயாய நமः, ஓம் கீம் வாமதேவ குப்யாய நமः, ஓம் சத்யோஜானமூர்த்தயே நமः, गां हृदयाय नमः, गीं शिरसे नमः, गुं शिखायै नमः, गीं कवचाय नमः, गौं नेत्रेभ्यो नमः, गः अस्त्राय नमः। मूलेन ऐकं विधाय अस्त्रेण संरक्ष्य वजेनामुण्यमूलेन धेनुमुद्राम् अमृतमुद्रां दत्त्वा सकृद आत्मासमाख्येन पाद्याचमनाख्यानि दत्त्वा नानाविचाराणि विधाय गन्धपुष्पदूर्वाक्षतैः अभ्यस्य। ஒய்ஃபு பேச்ச கேட்குறாரு. द्वितीयावर्णे वरदादिभ्यो नमः, तृतीयावर्णे शुक्रभूतादिभ्यो नमः, तुर्यावर्णे इन्द्रादिभ्यो नमः, पञ्चमावर्णे नाराचादिभ्यो नमः। सर्वोपचारैः सम्पूज्य। அந்த மூணு கலசத்துலேயே பாரில் கலந்து விட்ருங்க கடைசியில். அதான் சிலவு கொஞ்சம். யார் அங்கே வந்து நம்ம குருக்கள் எது நவகிரகம் இங்கே இருக்கிறது சிவனுக்கு. ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमां शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते।